तत्र एवं सति यथाभूत ब्रह्मात्मविषयमपि ज्ञानं न चोदनातन्त्रं विधेयं नास्ति इति। ज्ञानस्य क्रियात्वमेव नास्ति इति एकः पक्षः, क्रियात्वस्य अङ्गीकारेपि विधेयक्रियात्वं नास्ति इति तु सर्वथा अङ्गीकर्तव्यमेव इति। इदानीं शङ्का भवति, यदि एवं तर्हि आत्मा वा अरे द्रष्टव्यः श्रोतव्यः इत्यादि विधयः कथम् उपपद्यन्ते? तत्र श्रवणं मननं निदिध्यासनं च विधीयते, तेषां क्रियात्वपक्षे क्लेशो नास्ति, पक्षद्वयं वर्तते। तावन्मात्रं न, धात्वर्थत्वात् क्रियात्वम् इत्येतावन्मात्रं न, श्रवणं नाम तादृशमानसव्यापारः, बुद्धिपूर्वकं सम्पाद्यमानः मानसव्यापारः, न्यायानुसन्धानं श्रवणं, वाक्यतात्पर्यनिर्णायकन्यायानुसन्धानं श्रवणम्। एवं रीत्या यदा श्रवणं नाम काचन क्रिया, मननमपि क्रिया, निदिध्यासनमपि क्रिया इति पक्षे विधानं सम्भवति। परन्तु यदा शाब्दबोध एव श्रवणम्, अनुमितिरेव मननम् इति स्वीक्रियते, क्रियात्वपक्षे विधानं सम्भवति। वृत्तिरेव क्रिया इत्युच्यते। सत्यम्, एवं तद् आकस्मिकं ज्ञानं न इति। अत एव बुद्धिपूर्वकं युक्ति अनुसन्धानम् इत्युच्यते किल। युक्ति अनुसन्धानं नाम एवमेव स्वरसतः जायमानं ज्ञानं न, तत्र कश्चन प्रयत्नजन्यः व्यापारः अस्ति, अन्तःकरणवृत्तिरेव, परन्तु प्रयत्नजन्यो व्यापारः वर्तते श्रवणस्थले मननस्थले च इति। तथा किञ्चित् वक्तुं शक्यते। एवं वा? तथा न तत्र श्रवणशब्देन तर्कः उच्यते, स तु प्रयत्नजन्यः व्यापारः भवति। ज्ञानविशेषः खलु सः, आपादनं तद्बुद्धिपूर्वकं क्रियते। यदि एवं स्यात्, यदि एतद् ब्रह्मपरं न स्यात् प्रकरणं, तर्हि ब्रह्मपर उपक्रमोपसंहारो न स्याताम्। एतादृशरीत्या अनुसन्धानं प्रयत्नजन्यं वर्तते। एव तथैव अवश्यं तद् ज्ञानं शुद्धं ज्ञानं न इति। एवमेव स्वरसतः प्रमाणेन उत्पद्यमानं ज्ञानं न तत्। एवं तर्कस्तु प्रमा इत्यपि नोच्यते, तर्कस्तु प्रमा न। एवं सहकारी कश्चन आपादनविशेषः सः तदस्ति। तत् ज्ञानम् इति प्रयत्नजन्यत्वादेव तत् ज्ञानमिति नोच्यते अस्माकं रीत्या। नैयायिकैस्तु ज्ञानविशेषः इति उच्यते तर्कः। ज्ञानं न, चित्तवृत्तिः भवति, काचन चित्तवृत्तिः, तर्कः इति उच्यते। चित्तवृत्तिः सर्वापि ज्ञानमिति केनापि नोच्यते किल। इच्छा प्रयत्नादयः अपि चित्तवृत्तयः एव अस्माकं रीत्या। कामसङ्कल्पो विचिकित्सा सर्वासां ज्ञानत्वं नास्ति। इदं सर्वं तर्कादिकं तु ज्ञानसदृशः कश्चन वृत्तिविशेषः, तेषां विधेयक्रियात्वं सम्भवति। अथापि श्रवणादीनां ज्ञानत्वपक्षे कथं तद्विधातुं शक्यते इति शङ्कायां तत्र उच्यते, तद्विषये लिङ्गादयः श्रूयमाणाः अपि अनियोज्यविषयत्वात् कुण्ठीभवन्ति उपलादिषु प्रयुक्तक्षुरतैक्ष्ण्यादिवत् अहेय अनुपादेयवस्तुविषयत्वात् इति। लिङ्गादयः श्रूयन्ते तद्विषये, आत्मा श्रोतव्यः द्रष्टव्यः इत्यादि नाम तव्यप्रत्ययः श्रूयते। तत्र अनियोज्यविषयत्वात्, नियोज्यः विषयः नास्ति, तत्र नियोज्यः विषयो नास्ति इति कृत्वा ज्ञानं किल
नास्ति। नाम ज्ञानम् इदानीं नियोज्यं नास्ति, विधेयं नास्ति इति। यागपाकादिवत् नास्ति, ज्ञानं विधेयं नास्ति इति कृत्वा अनियोज्यविषयत्वात्, नियोज्यः विषयो नास्ति इत्यतः, नियोज्यः विधेयः विषयः नास्ति इति कृत्वा कुण्ठीभवन्ति, निष्फलीभवन्ति। तत्र दृष्टान्तः उपलादिषु प्रयुक्तक्षुरतैक्ष्ण्यादिवत्। उपलं नाम एतदेव, तस्य किं पदान्तरं वक्तव्यं, पाषाणखण्डः, दृढः पाषाणखण्डः उपलं, पारान्वरिले दृढः पाषाणखण्डः, तत्र क्षुरम् इदं खड्गं स्वीकृत्य एवं छेदनं क्रियते चेत् खड्गस्यैव अग्रभागः नष्टो भवति इतिवत्। यथा उपलादिषु प्रयुक्तं यत् क्षुरतैक्ष्ण्यं, क्षुरस्य तैक्ष्ण्यं, क्षुरस्य धारा निशिता दुरत्यया इति क्षुरशब्दः पठितः। क्षुरतैक्ष्ण्यादिवत् कुण्ठीभवन्ति अहेय अनुपादेय वस्तुविषयत्वात्। अहेय अनुपादेय वस्तु आत्मा, तद्विषयकम् इदं ज्ञानम् इति कृत्वा तत्र विधिर्न भवति इति। किमर्थानि तर्हि? किं हेतुद्वयम् उक्तम्? एवं सत्यम्, अत एव अनियोज्यविषयत्वम्। अनियोज्यविषयत्वं त्वे हेतुः अयम्, अनियोज्यविषयत्वे हेतुः। कथञ्चित् तस्य विधेयत्वसम्भवेपि तद् सङ्गतिः वक्तुं शक्यते। कथञ्चित् तस्य नियोगविषयत्वं ज्ञानस्य उच्यते चेदपि ब्रह्मविषयकं ज्ञानं न विधेयम् इति। किमर्थं नाम तस्य ज्ञानस्य विषयः वर्तते खलु ब्रह्म, तस्य अहेयत्वाद् अनुपादेयत्वाच्च सिद्धं वस्तु किल, सिद्धं वस्तु अहेयम् अनुपादेयं, तद्विषयकं ज्ञानं क्रियासम्बन्धि नास्ति। तत्र स्वयं क्रियात्वाभावात् अविधेयत्वम् एकं, स्वयं क्रियात्वाभावेपि क्रियासम्बन्धित्वेन विधेयत्वं भवति वा इत्युक्ते तदपि न इति वक्तुम् अहेय अनुपादेय वस्तुविषयत्वात् इत्युक्तं। क्रियासम्बन्धित्वेन विधेयत्वमपि न घटते इति एवं योजयितुं शक्यते। किमर्थानि तर्हि? आत्मा वा अरे द्रष्टव्यः श्रोतव्यः इत्यादीनि विधिच्छायानि वचनानि स्वाभाविकप्रवृत्तिविषयविमुखीकरणार्थानि इति ब्रूमः। इदं पङ्क्तिद्वयं युष्माभिः श्रुतं। आत्मा वा अरे द्रष्टव्यः श्रोतव्यः इत्यादीनि विधिच्छायानि वचनानि किमर्थानि? स्वाभाविकप्रवृत्तिविषयविमुखीकरणार्थानि। स्वाभाविकः यः, स्वाभाविकी या प्रवृत्तिः, रागद्वेषमूलिका प्रवृत्तिः, तद्विषयः बाह्यो विषयः, ततः विमुखीकरणार्थानि इति। यतः आत्मविषयकं श्रवणं युक्त्या एव प्राप्तम्, आत्मज्ञानाय तदेव कर्तव्यम् इति, अन्यस्य श्रवणेन न भवति इति। तथापि वासनावशात् अन्यत्र प्रवृत्तिः स्यात् इति कृत्वा तत्र अर्थवादच्छायया, अर्थवाद एव, अर्थवाद एव, अर्थवाद इव इति वक्तव्यम्, अर्थवाद एव इत्यपि वक्तुं शक्यते। किं भवति, अर्थवाद इव इति किमर्थं वक्तव्यमिति भाति, विधिसम्बन्धः नास्ति किल इति। अत्र विधिसम्बन्धो नास्ति, विधिशेषः खलु अर्थवादः, विधिशेषः अथवा निषेधशेषः। इदानीम् आत्मा वा रे द्रष्टव्यः श्रोतव्यः इति वाक्यम् अर्थवादः इति वक्तव्यं चेत् कस्य विधेरयम् अर्थवादः इति वक्तव्यम्। अत्र विधिरेव नास्ति, कथं तर्हि अर्थवादत्वम् इत्युक्ते अर्थवादः यत् कार्यं करोति तद्वत् करोति इति कृत्वा अर्थवाद इव इति वक्तव्यं। नाम विषयान्तरविमुखीकरणपूर्वकं
आत्मश्रवणं कर्तव्यम् इति अस्ति। तर्हि विषयान्तरविमुखीकरणाय किञ्चित् प्रेरणं दीयते, तदर्थम् अर्थवादः इति तेन अभिप्रायेण वक्तुं शक्यते। परन्तु विधिशेषः इति नास्ति। तथापि प्रकारान्तरेण यदि उच्यते तर्हि विधिशेषत्वं प्रकारान्तरेण वक्तुं शक्यते। विधिर्नाम प्रवर्तकं वचनं विधिः इति मास्तु, अज्ञातार्थज्ञापकं वचनं, स्वार्थतात्पर्यकं तात्पर्यवत् वाक्यम् इत्युक्ते ब्रह्मस्वरूपप्रतिपादकं वाक्यं, मोक्षोद्देशेन ब्रह्मस्वरूपज्ञानस्य कारणत्वबोधकं वाक्यं, मोक्षं प्रति कारणम् इति बोधकं तत्त्वमस्यादिवाक्यम् इत्येव स्वीकुर्मः। एवञ्च तत्त्वमस्यादिवाक्यं विधिः वस्तुस्वरूपम् अज्ञातं मानान्तरेण अज्ञातम् उपदिशति तावन्मात्रेण विधिः, यद्यपि प्रवर्तकं वचनम् इति लक्षणं नास्ति। अज्ञातार्थज्ञापको वेदभागो विधिः इत्यपि लक्षणं वर्तते, तदनुसारेण अयमपि विधिः, तच्छेषत्वं वक्तुं शक्यते। तदनुसारेण भूतार्थवादो नाम मानान्तरेण प्राप्तस्यैव अनुवादः, एवं किल, मानान्तरेण प्राप्तं श्रवणं कर्तव्यम्, अन्यः उपायो नास्ति इति, तस्यैव प्रेरणाय पुनः कथनम् इति स्वीकर्तुं शक्यते। यो हि बहिर्मुखः प्रवर्तते पुरुषः, तदेव उपपादयति, पश्यन्तु, यो हि बहिर्मुखः पुरुषः प्रवर्तते, बहिर्मुखः बाह्येषु विषयेषु आसक्तः पुरुषः प्रवर्तते, इष्टं मे भूयात् अनिष्टं मा भूत् इति न च तत्र आत्यन्तिकं पुरुषार्थं लभते, तम् आत्यन्तिकपुरुषार्थवाञ्छिनं स्वाभाविककार्यकरणसङ्घातप्रवृत्तिगोचरात् विमुखीकृत्य प्रत्यगात्मस्रोतस्तया प्रवर्तयन्ति। अनेन अभिप्रायेण अर्थवादः इति। विधिच्छायः अर्थवादः। केचन अर्थवादाः विधिवत् भासन्ते, विधिवन्निगदः इत्यपि उच्यते मीमांसकैः। विधिवन्निगदः, विधितुल्यं दृष्ट्वा विधिरिति भाति, परन्तु विधिर्न, किन्तु अर्थवाद एव। एवं विधानि बहूनि वाक्यानि वर्तन्ते। विधिवन्निगदाधिकरणम् इति अधिकरणमेव अस्ति। विधिवत् प्रतीयमानस्य वाक्यस्य तत्र अर्थवादत्वं निर्णयः कथं कर्तव्यः इति तत्र युक्तिरुपन्यस्ता। किमपि नास्ति, विधेयः विषयः तत्र नास्ति चेत् अर्थवादः इत्येव। विधेयत्वं वक्तुं यत्नः कर्तव्यः, यदि न सम्भवति तर्हि अर्थवादे प्रविशति, अर्थवादकोटौ प्रविशति इत्येव। अयमपि विधिसदृशः अर्थवादः। अतः विधिच्छायानि वचनानि इति भाष्यकारैरुक्तम्। अर्थवादः प्रवर्तते इत्युक्ते प्रेरणार्थमित्येव। अर्थवादः किं करोति? प्रेरणं करोति। किम् अभिप्रेत्य प्रेरणं करोति इति वक्तव्यं किल। अनेन अभिप्रायेण प्रेरणं करोति। वायुर्वै क्षेपिष्ठा देवता इत्युक्ते कथं प्रेरणं करोति? वायुः क्षिप्रगामिनी देवता भवति, अतः अस्यापि कर्मणः फलं तद्देवताकस्य अस्य कर्मणः फलं क्षिप्रं भवति इत्यभिप्रायेण स्तौति। कश्चन गुणः, प्राशस्त्योपस्थापकः कश्चन अंशः वक्तव्यः, तदुच्यते भाष्यकारैः। यो हि बहिर्मुखः प्रवर्तते पुरुषः, इष्टं मे भूयात् अनिष्टं मा भूत् इति बहिर्मुखः प्रवर्तते। परन्तु मुमुक्षुरपि तथा प्रवर्तेत बाह्येषु विषयेषु। इष्टं मम निःश्रेयसम् इष्टं वर्तते, तदर्थं किञ्चित् बाह्येषु विषयेषु प्रवृत्तिः, तेन तस्य उपयोगः स्यात् इति प्रवर्तमानं पुरुषं प्रति तत्र उच्यते। आत्यन्तिकं पुरुषार्थं तेन न लभ्यते, आत्यन्तिकं पुरुषार्थं सः न लभते, तम् आत्यन्तिकपुरुषार्थवाञ्छिनं मुमुक्षुम् इत्यर्थः। आत्यन्तिकपुरुषार्थवाञ्छिनं मुमुक्षुं स्वाभाविककार्यकरणसङ्घातप्रवृत्तिगोचरात् विमुखीकृत्य इत्यस्ति वा? अस्तु, स्वाभाविकात् कार्यकरणसङ्घातप्रवृत्तिगोचरात् विमुखीकृत्य प्रत्यगात्मस्रोतस्तया, प्रत्यगात्माभिमुख्येन, स्रोतः इत्युक्ते प्रवाहः, प्रत्यगात्मप्रवाहीकरणं, प्रत्यगात्मनि एकाग्रता सम्पादनं, तदर्थं प्रवर्तयन्ति। आत्मा वा अरे द्रष्टव्यः इत्यादीनि
प्रवर्तयन्ति इत्युक्ते न प्रवर्तयन्ति इत्यर्थः, प्रवृत्तौ प्रेरयन्ति इत्यादीनि। तस्य आत्मान्वेषणाय प्रवृत्तस्य अहेयम् अनुपादेयञ्च आत्मतत्त्वम् उपदिश्यते। आत्मान्वेषणाय आत्मस्वरूपज्ञानाय प्रवृत्तस्य कृते अहेयम् अनुपादेयञ्च आत्मतत्त्वम् उपदिश्यते। इदं सर्वं यदयम् आत्मा यत्र त्वस्य सर्वम् आत्मैवाभूत् तत् केन कं पश्येत् केन कं विजानीयात् विज्ञातारमरे केन विजानीयात् अयमात्मा ब्रह्म इत्यादिभिः श्रुतिवाक्यैः। तदपि अकर्तव्यप्रधानम् आत्मज्ञानं हानाय उपादानाय वा न भवति इति तत् तथैव इत्यभ्युपगम्यते। तद् अन्यक्रियासम्बन्धित्वेन न, यद् उपदिश्यते तत् तथैव तावदेव इति अभ्युपगम्यते। श्रवणं प्राप्तमेव अत एव खलु अपूर्वविधित्वपक्षः निराकृतः। अपूर्वविधित्वपक्षः निराकृतः किल। एवं न्यायेन प्राप्तम्, आम्, व्याप्तिबलात् प्राप्तम्। आत्मसाक्षात्काराय आत्मसाक्षात्कारं यः इच्छति तेन साक्षात्कारो नाम ज्ञानं प्रमा, तर्हि प्रमां प्रति कारणम् अन्वेष्टव्यं। कारणं भवति वेदान्तवाक्यम्, अन्यत् किमपि तत्र कारणं नास्ति। तर्हि कारणव्यापारेण फलं भवति इति लोके सिद्धं। प्रकृते च प्रमारूपं फलम् अपेक्षते, तर्हि प्रमाणव्यापारः तत्र अपेक्षते। तर्हि वेदान्तवाक्यादेव इदं प्राप्यते इति ज्ञायते। वेदान्तवाक्यं पठितं किमर्थम् आत्मसाक्षात्कारो न जायते इत्युक्ते तत्र तात्पर्यसंशयभ्रमः, तात्पर्यसंशयो वा तात्पर्यभ्रमो वा सम्भाव्यते। तर्हि तन्निवृत्तिरपेक्षते। तदर्थम् उपायः अन्वेष्टव्यः। तच्च श्रवणमेव, तात्पर्यनिरूपणमेव। तात्पर्यनिरूपणं च तत्रैव कर्तव्यम्। एतत् सर्वं न्यायेन अवगन्तुं शक्यते। अन्यत्र कुत्रचित् तात्पर्यविचारं कृत्वा अस्य उपयोगो नास्ति इत्येवम् आलोचयतः वेदान्तवाक्येषु श्रवणं कर्तव्यं। मानान्तरविरोधाय तत्रैव यत्नः कर्तव्यः, मननं कर्तव्यं। सर्वं लोकतः प्राप्यते इत्येव। एवञ्च एवम् उपदेशः वस्तुतत्त्वम् उपदिश्यते वेदान्तवाक्यैः तावदेव। यद् वस्तुतत्त्वम् उपदिश्यते तत् तथैव अस्माभिः अवगम्यते, अभ्युपगम्यते। अलङ्कारो ह्ययमस्माकं यद् ब्रह्मात्मावगतौ सत्यां सर्वकर्तव्यता हानिः कृतकृत्यता च इति। अलङ्कारः भूषणं यद् अस्माकं मते, अस्माकं नाम अस्माकं मते किं भूषणम्, अत्र दोषो न, इदं गुणः अयं। दोषः इति कुतः सम्भाव्यते इत्युक्ते अवगतं वस्तु कुत्रचित् विनियुज्यते न विनियुज्यते चेत् अवगमनं व्यर्थं किल इति। अवगतं वस्तु अन्यत्र न विनियुज्यते चेत् अवगमः व्यर्थो जातः। त्वया एतावत् पठितं न क्रियते किमपि, तद् लौकिकविद्यायां युज्यते। लौकिकविद्यायां न आत्मविद्यायामपि साक्षात्कारपर्यन्तं युज्यते। साक्षात्कारो जातश्चेत् कर्तृत्वभोक्तृत्वादि बन्ध एव निवृत्तश्चेत् इतः परं न क्रियते इत्युक्ते सः दोषो न, तस्य कार्यं न विद्यते अस्ति किल। अतः अलङ्कारो ह्ययमस्माकं यद् ब्रह्मात्मावगतौ सत्यां सर्वकर्तव्यता हानिः कृतकृत्यता च। कृत्यं सर्वं कृतम्, इतः परं कृत्यं नास्ति, कृतियोग्यं किमपि न पश्यामः। अतः तथा च श्रुतिः आत्मानं चेद् विजानीयात् अयमस्मीति पुरुषः किमिच्छन् कस्य कामाय शरीरम् अनुसञ्ज्वरेत्। आत्मानं चेद् विजानीयाम् अयमस्मि इति पुरुषः, इदमेव मम स्वरूपम् इति यदि आत्मस्वरूपं विजानीयात् तर्हि किमिच्छन् कस्य कामाय शरीरम् अनुसञ्ज्वरेत्। शरीरस्य ज्वरणम् अनु आत्मा किमर्थं ज्वरणं प्राप्नोति। आत्मनः ज्वरणं नावश्यकम्। आत्मनि उद्वेगः किमर्थं, शरीरे किञ्चित् भवति, शरीरम् अनुसञ्ज्वरेत् किमर्थम् इति। अस्माकं तु शरीरस्य क्लेशे जाते मम क्लेशः इति अध्यासः अनुभूयते खलु, सः तस्य न भवति।
उद्वेगादिकम् उद्वेगादिकं किमिच्छन् कस्य कामाय शरीरम् अनुसञ्ज्वरेत् इति बृहदारण्यकवाक्यम् एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत इति कृतं कृत्यं कृत्यं कृतं येन सः कृतकृत्यः इतः परं कर्तव्यं नास्ति इति च स्मृतिः तस्मान्न प्रतिपत्तिविधिविषयतया ब्रह्मणः समर्पणम् आरम्भे प्रतिपत्तिविषये अपरे तु प्रतिपत्तिविधिविषयतया ब्रह्म समर्प्यते न स्वप्राधान्येन इति पृष्टं तस्य खण्डनं कृत्वा निगमनं कृतं यदपि केचिदाहुः केचित् नाम मीमांसकं मन्याः केचित् वस्तुतो मीमांसकाः एवं न ब्रूयुः मीमांसकं मन्याः कदाचित् किं ब्रूयुः न नास्ति इतः परम् अन्यद् वर्णकं नास्ति एतावदेव वर्णकद्वयमेव प्रतिपत्तिशब्दः सत्यं भ्रमप्रमासाधारणज्ञानमात्रं प्रतिपत्तिशब्देन उच्यते अत्र प्रकृते च उपासनं गृह्यते उपासनपरं प्रतिपत्तिः इति शब्दस्य वाच्यार्थः उपासनम् इति नास्ति अत्र भाष्यकारैः प्रतिपत्तिशब्दः उपासनपरतया प्रयुक्तः तावदेव प्रतिपत्तिः इत्युक्ते उपासनम् इति वाच्यार्थः इति न चिन्त्यतां ज्ञानम् इत्यर्थः तावदेव प्रतिपत्तिर्नाम ज्ञानं तावदेव यदपि केचिदाहुः इति वर्णकान्तरं न कुतः अस्यैव प्रश्नस्य समाधानाय किञ्चित् शेषभूतं किञ्चित् उच्यते तावदेव नूतनप्रश्नो नास्ति अयं पूर्वमेव पृष्टस्य समाधानमेव दीयते अयं प्रश्नोपि पूर्वमेव पृष्टः कृतः प्रवृत्तिविधि तच्छेषव्यतिरेकेण केवलवस्तुवादी वेदभागो नास्ति प्रवृत्ति निवृत्ति इत्यस्ति वा विधि इत्यपि अस्ति वा अस्तु अत्र निवृत्तिशब्दः गतः निवृत्तिः इति सम्यगेव अपेक्षते एवम् अपेक्षते वा अपेक्षते प्रवृत्तिविधि इति पर्याप्तमिति भाति दृष्ट्वा वदामि प्रवृत्तिविधिः इति पर्याप्तमिति भाति प्रवृत्तिविधि तच्छेषव्यतिरेकेण पश्यामः केवलवस्तुवादी वेदभागो नास्ति इति केवलवस्तुवादी केवलवस्तुस्वरूपमात्रप्रतिपादकः कश्चन वेदभाग एव भवितुं नार्हति प्रवृत्त्यर्थं निवृत्त्यर्थमिति योजयामः निवृत्त्यर्थं वा प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येनोपदिश्येत तच्छास्त्रमभिधीयते इति आभाणकमस्ति प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येन उपदिश्येत नित्येन वा कृतकेन वा येन न नित्येन इति करणे नित्येन वेदे नित्येन इत्यस्य नित्येन शब्देन इत्यर्थः वेदेन इत्यर्थः कृतकेन इत्युक्ते स्मृतिरूपेण इत्यर्थः पौरुषेयवाक्येन पौरुषेयं वा अपौरुषेयं वा यत्किञ्चित् वाक्यं उपदेशं करोति किल तत् कीदृशं प्रवृत्तिर्वा निवृत्तिर्वा प्रवृत्त्यर्थं वा प्रेरयति प्रवृत्तिं वा उपदिशति निवृत्तिं वा उपदिशति प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा पुंसां येन वाक्येन उपदिश्येत तत् वाक्यं शास्त्रमभिधीयते तदेव शास्त्रं नाम इति शास्त्रतात्पर्यविदां वचनं तर्हि तदेव मनसि निधाय प्रष्टव्यं प्रवृत्तिनिवृत्तिविधि तच्छेषव्यतिरेकेण इत्युक्ते प्रवृत्ति साक्षात् प्रवृत्तिपरं वाक्यं भवति साक्षात् निवृत्तिपरं वाक्यं भवति अथवा तच्छेषपरं वाक्यं भवति अर्थवादः एवञ्च प्रवृत्तिविधिः निवृत्तिविधिः निवृत्तिरपि विधीयते निषेधोपि विधिः इति वक्तुं शक्यते निषेधविधिः इति प्रयोगः अस्ति पर्युदासस्तु अवश्यं विधिरेव मया प्रतिषेधः उच्यते पर्युदासोपि विधिरेव प्रतिषेधस्थलेपि विधिः इति व्यवहारः अस्ति निवृत्त्यर्थं एवं निवर्तनां प्रतिपादयति साक्षात्
सा च निवर्तना मानान्तरेण अप्राप्ता किल, अतः विधित्वव्यवहारः तावदेव। एवञ्च प्रवृत्तिं वा बोधयति निवृत्तिं वा बोधयति तच्छेषभूतं वा किञ्चित् प्रतिपादयति अर्थवादः। एतदपेक्षया अतिरिक्तः वेदभागः न भवितुमर्हति इति यत् पृष्टम्। अयं प्रश्नस्तु पूर्वमेव कृतः किल, नूतनप्रश्नो न। तन्न औपनिषदस्य पुरुषस्य अनन्यशेषत्वात्। पश्यन्तु वेदान्तवाक्यानि पश्यन्तु, तत्र अनन्यशेषः पुरुषः आत्मा प्रतिपाद्यते। सः प्रवृत्तिर्न निवृत्तिर्न तच्छेषोऽपि न। तच्छेषोऽपि न इति कुतः? कर्तृत्वभोक्तृत्वादिशून्यस्य प्रतिपादनात्। कर्ता आत्मा प्रतिपाद्यते चेत् प्रवृत्तेः शेषः भवति, प्रवृत्त्यङ्गं भवति। कर्तृत्वेन प्रवृत्त्यङ्गं भवति, भवेन्नाम, परन्तु तथा नास्ति। अतः अनन्यशेषः आत्मा अत्र उपनिषत्सु प्रतिपाद्यते। योऽसौ उपनिषत्स्वेव अधिगतः पुरुषः असंसारी ब्रह्म उत्पाद्यादिचतुर्विधद्रव्यविलक्षणः। उत्पाद्यं विकार्यम् इत्यादि चतुर्विधं द्रव्यं निष्पाद्यं वस्तु तद्विलक्षणः। स्वप्रकरणस्थः इत्युक्ते अन्यप्रकरणे अन्यसम्बन्धितया उक्तो न, आत्मनः प्रकरणमेव इदम्। एतादृशम् आत्मतत्त्वं तात्पर्येण बोधयितुमेव प्रवृत्तम् इदं वाक्यम्। इदं न वाक्यं नाम इमानि वाक्यानि छान्दोग्ये 6 अध्याये वर्तते प्रकरणं। जीवब्रह्म ऐक्यं बोधयितुमेव तत् प्रवृत्तमस्ति, कृत्स्नं प्रकरणम् इति स्थितिः। तर्हि स्वप्रकरणस्थः अनन्यशेषः, अन्यशेषो न। नासौ नास्ति नाधिगम्यते इति वा शक्यं वक्तुं वदितुं। एतादृशः आत्मा नास्ति, नैव अवगम्यते वेदान्तवाक्येभ्यः इति वक्तुं न शक्यते। वाक्यानि पठ्यन्तां तादृशम् आत्मस्वरूपं प्रतीयते, ततः न अधिगम्यते इति कथं वक्तुं शक्यते? स एष नेति नेत्यात्मा इत्यात्मशब्दात्। आत्मापि स एव इति आत्मशब्दोऽपि प्रयुक्तः बृहदारण्यके। नेति नेत्यात्मा इत्युक्तं, नेति नेत्यात्मा इति प्रयोगः। कः अर्थः? नेति नेति इत्येवं रूपेण अवगन्तव्यः इत्यर्थे। अयं नेति नेत्यात्मा, विशेषणप्रतिषेधेन अवगन्तव्यः आत्मा इत्यात्मशब्दात्। आत्मनश्च प्रत्याख्यातुम् अशक्यत्वात्। ब्रह्म इत्युक्ते आत्मापेक्षया अन्यत् किञ्चित् वस्तु स्यात्, तर्हि कथञ्चित् प्रत्याख्यातुं शक्यते। आत्मस्वरूपमेव, आत्मस्वरूपं कथं प्रत्याख्यातुं शक्यते? स य एव निराकर्ता तस्यैव आत्मत्वात्। यः प्रतिषेधं कुर्यात् सः स्वस्यैव स्वरूपं प्रतिषेधति वा? तर्हि स्वस्य स्वरूपं प्रतिषिध्य किं निराकरोति सः? अन्यत् निराकर्तुं शक्यते, अन्यत् चेत् निराकर्तुं शक्यते। निराकर्तुरेव यत् स्वरूपं तद् यदि निराक्रियते तर्हि निराकरणं कुत्र तिष्ठति? निराकरणक्रियायाः आश्रयो न भवति। निराकर्तुरेव स्वरूपं, तस्मात् निराकर्तुं सः न शक्नोति। निराकर्तृत्वविशिष्टं स्वरूपं निराकर्तुं शक्यते। निराकर्तुः यत् स्वरूपं तद्वस्तुगत्या निराकर्तृत्वादिविशिष्टं न, निराकरणक्रियाकर्तृत्वविशिष्टं न, किन्तु अन्यदेव एवं वक्तुं शक्यते। परन्तु अन्ततो गत्वा किञ्चित् परिशिष्यमाणं तत्र अपेक्षते किल, तदपि नास्ति चेत् कथं निराकर्तुं शक्यते? यदि परिशिष्यमाणं किञ्चित् स्वरूपम् अन्ततः अवशिष्यते, तत्र आरोपितं निराकरणक्रियाकर्तृत्वम् आदाय यः अहं शुद्धः सः आरोपितनिराकर्तृत्ववान्, निराकरणक्रियाकर्तृत्वम् एतत् सम्भवति। तत् स्वरूपमेव नावशिष्यते चेत् निराकरणक्रिया कुत्रचित् तिष्ठति वा? नास्ति किल। अतः स्वरूपमेव इदम् उपदिश्यमानं वर्तते, ब्रह्म ब्रह्म इति। अतः तत् निराकर्तुं न शक्यते। इदानीं शङ्का, ननु आत्मा अहं प्रत्ययविषयत्वात् उपनिषत्स्वेव विज्ञायते इत्यनुपपन्नम्। आत्मा अहम् इति अनुभूयते किल, तर्हि प्रत्यक्षेण अवगम्यते, तर्हि उपनिषत्स्वेव विज्ञायते इति कथम् इति अनुपपन्नम् इति चेन्न।
तत् साक्षित्वेन प्रत्युक्तत्वात्। अवगतं वा? अहमिति अनुभूयमानं यत् स्वरूपं तन्न उपनिषत्सु विज्ञायते। तत् साक्षी, तस्य कश्चित् साक्षी वर्तते, स एव उपनिषदः प्रमेयभूतः। एवञ्च यादृशं तत्र लोके प्रतीयते इन्द्रियादिना तदत्र न वेद्यं वर्तते इति कृत्वा वेदान्तस्य अतिरिक्तं प्रमेयम् अस्त्येव। तत् साक्षित्वेन प्रत्युक्तत्वात्। न हि अहं प्रत्ययविषय कर्तृव्यतिरेकेण तत् साक्षी सर्वभूतस्थः समः एकः कूटस्थनित्यः पुरुषः विधिकाण्डे तर्कसमये वा केनचित् अधिकतः सर्वस्यात्मा। विधिकाण्डे कर्मकाण्डे एतादृशः साक्षी अवगतो वा? न अवगतः। अहं प्रत्ययविषयः अवगतः, सः कर्ता इत्यवगतम्। अहं प्रत्ययविषयः शरीराद्यतिरिक्तः यागादिकर्ता, यागपाकादिकर्ता, लौकिकवैदिकक्रियायाः कर्ता अवगतः, सः अवगन्तव्यः अवश्यं तर्केण। तन्नावगम्यते। अहं प्रत्ययविषय कर्तृव्यतिरेकेण तस्य साक्षी, तस्यापि साक्षी शुद्धात्मा, सः सर्वभूतस्थः समः एकः कूटस्थनित्यः पुरुषः। किम् अवगतो वा? विधिकाण्डे तर्कसमये वा? तर्कसमयो नाम तार्किकाणां सिद्धान्तः तर्कसमयः। तत्र अवगतो वा? न अवगतः। केनापि न अधिगतः, सर्वस्य आत्मा। स च तादृशः आत्मा उपनिषत्सु मम स्वरूपम् इति प्रतिपाद्यमानमस्ति। तत् केनचित् प्रत्याख्यातुं न शक्यः। विधिशेषत्वं वा नेतुं, विधिशेषत्वं नेतुमपि न शक्यते। कुतो न शक्यते? एतादृशम् आत्मस्वरूपम् अवगत्य किञ्चित् कर्तव्यमिति वक्तुं न शक्यते, अकर्तृत्वात्। अकर्त्रात्मस्वरूपम् अवगत्य अवगतस्य अकर्तुः आत्मनः क्रियाकर्तृत्वेन निवेशनं कथं सम्भवति? न सम्भवति इत्यर्थः। आत्मत्वादेव च सर्वेषां न हेयः नाप्युपादेयः। आत्मत्वादेव हेयोऽपि न उपादेयोऽपि न। न, सः उपनिषदो न। सत्यं। अहम् अवगतम्। अहम् इत्यनुभवे विशिष्टस्य विषयत्वे शुद्धस्यापि विषयत्वमस्ति। तर्हि अवगतमेव इति न वक्तव्यं। यतोहि लोके अवगतम् इति कदा व्यवहारः? ज्ञानेन विषयीकृतम् इत्येतावता अवगतम् इति व्यवहारो नास्ति। अवगतम् इति व्यवहारः कदा इत्युक्ते तत्प्रयुक्तसंशयविपर्यादि अनुत्पत्तिः। इतः परं संशयविपर्यादिकं यथा न स्यात् तादृशं ज्ञानं जातं चेत् अवगतम् इति व्यवहारः। अन्यथा पश्यन्तु, शुक्तौ इदं रजतम् इति भ्रमकाले शुक्तिः अवगता वा? अवगता, परन्तु अवगता इति व्यवहारो नास्ति। इदं त्वेन अवगत इव शुक्तिः। इदं त्वेन अवगता अपि आरोपितरजततादात्म्येन अवगता इति कृत्वा अयम् अवगमः प्रयोजनशून्यः। संशयविपर्यादिविरोधी नास्ति। शुक्तिस्वरूपसंशयविपर्यादिविरोधी अयम् अवगमो नास्ति। सङ्कीर्णरूपेण अवगतः। तस्मात् अवगतम् इति लोके व्यवहारो नास्ति। तस्मात् शुद्धं स्वरूपम् आरोपिततादात्म्यं विना आरोपित अंशरहितं तन्मात्रं यदा ज्ञायते तदा एव अवगतम् इति व्यवहर्तुं शक्यते, अन्यथा न शक्यते। अनन्तरं आत्मत्वादेव च सर्वेषां न हेयः नाप्युपादेयः। सर्वं हि विनश्यत् विकारजातं पुरुषान्तं विनश्यति। यद्यद् विनश्यति, कियत्पर्यन्तं विनश्यति? स्वस्वरूपपर्यन्तम्, आत्मस्वरूपपर्यन्तं विनश्यति। पुरुषो हि
विनाशहेत्वभावात् अविनाशी विक्रियाहेत्वभावात् कूटस्थनित्यः। न भवति, तद् निश्चयात्मकज्ञानं न भवति, तत् अवश्यं कृत्यमस्ति। एवमेव एवं सर्वं हि विनश्यद् विकारजातं पुरुषान्तं विनश्यति पुरुषो हि विनाशहेत्वभावाद् अविनाशी विक्रियाहेत्वभावाच्च कूटस्थनित्यः। अत एव नित्यशुद्धबुद्धमुक्तस्वभावः। तस्मात् पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः तं तु औपनिषदं पुरुषं पृच्छामि इति च औपनिषदत्वविशेषणं पुरुषस्य। पुरुषः औपनिषदः कुतः उपनिषत्स्वेव अधिगम्यः इति अवधारणपूर्वकम् इदं विशेषणं सङ्गच्छते। उपनिषत्सु प्राधान्येन प्रकाश्यमानत्वे उपपद्यते, अन्यथा इदं विशेषणं व्यर्थं स्यात्। उपनिषत्सु अपि अवगम्यते अन्यत्रापि अवगम्यते चेत् उपनिषत्सु इति किमर्थं वक्तुम् औपनिषदत्वविशेषणं व्यर्थं स्यात्। अतः व्यर्थं मा भूत् इत्येतदर्थं तस्य स्वरूपं कीदृशम् इति ज्ञायते, उपनिषत्स्वेव अवगम्यः इति ज्ञायते। सावधारणं वाक्यम्। अतः भूतवस्तुपरो वेदभागो नास्ति इति वचनं साहसमात्रं। भूतवस्तुप्रतिपादकं वेदवाक्यं नास्ति इति कथनं साहसमात्रम् आपाततः उच्यते, तावदेव। यद्यपि शास्त्रतात्पर्यविदाम् अनुक्रमणं दृष्टो हि तस्यार्थः कर्मावबोधनम् इत्येवमादि तत्र आरम्भे उक्तं। शास्त्रतात्पर्यविदः आहुः इति। शास्त्रतात्पर्यवित् इत्यनेन शबरस्वामी गृहीतः। शबरस्वामी मीमांसाभाष्यकारः चोदनालक्षणोऽर्थो धर्मः इति सूत्रस्य व्याख्यानं कुर्वन् किमुक्तवान्, दृष्टो हि तस्यार्थः कर्मावबोधनं, वेदस्य कर्मावबोधनमेव दृष्टं प्रयोजनम् इत्युक्तम्। इत्येवमादि उक्तं किल, सत्यं। तत्र तात्पर्यं किम् इति वदति। जैमिनेः वा शबरस्वामिनो वा भ्रान्तिर्नास्ति, किमर्थं तथा लिखति तर्हि इति चेत् तद्धर्मजिज्ञासाविषयत्वात् विधिप्रतिषेधशास्त्राभिप्रायं द्रष्टव्यं। धर्मजिज्ञासा किल तत्र उपक्रान्ता, तदनुसारेण तथा उक्तम् इति अवगन्तव्यम्। अत एव तैः भ्रान्तिप्राप्ता इत्यपि नास्ति, तद्दृष्ट्वा तव भ्रान्तिप्राप्ता तावदेव। तत्र जैमिनेः भ्रान्तिरस्ति इति न। धर्मजिज्ञासा विषयत्वात्, धर्मजिज्ञासा किल तत्र उपक्रान्ता, धर्मजिज्ञासां यः करोति धर्मप्रतिपादकवाक्ये एवं स्थितिरस्ति, तत्र कर्मावबोधनमेव प्रयोजनं वक्तव्यम् इति तदभिप्रायं द्रष्टव्यम्। अपि च आम्नायस्य क्रियार्थत्वाद् अनर्थक्यम् अतदर्थानाम् इत्येतदेकान्तेन इत्युक्ते अत्रापि एवमेव वक्तव्यमिति। आम्नायस्य क्रियार्थत्वाद् अनर्थक्यम् अतदर्थानाम् इदमपि जैमिनीयं सूत्रं कर्मकाण्डाभिप्रायं द्रष्टव्यम् इत्येव। नो चेत् तवापि क्लेशो भवति इति उच्यते। आम्नायस्य क्रियार्थत्वाद् अनर्थक्यम् अतदर्थानाम् इत्यस्य यथाश्रुतार्थः त्वयापि निरूपयितुं न शक्यते इति उच्यते पश्यतु। आम्नायस्य क्रियार्थत्वाद् अनर्थक्यम् अतदर्थानाम् इत्येतत् एकान्तेन अभ्युपगच्छतां, नाम सर्वथा कुत्रापि व्यभिचारो नास्ति तस्य इत्येवं नियमः अयम् इति यः अभ्युपगच्छतां भूतोपदेशानर्थक्यप्रसङ्गः। कर्मकाण्डे एव क्लेशो भवति इति उच्यते। भूतोपदेशः कर्मकाण्डे नास्ति वा? अस्ति, तस्य अनर्थक्यं स्यात्। दध्ना जुहोति इत्यस्ति। दध्ना जुहोति इति वाक्यं किं विधत्ते, किं विधायकं? होमविधायकं वा? न, होमोद्देशेन दधिविधायकम्। अस्तु, होमस्तु प्राप्तः, अग्निहोत्रं जुहोति इत्यनेन होमस्य प्राप्तत्वात् प्राप्तहोमोद्देशेन दधिविधायकं किल तद्वाक्यं। तर्हि तस्य वाक्यस्य विधेयं किं? दधि इति वक्तव्यं। दधि च भूतवस्तु। तर्हि भवता किमुक्तं, भूतवस्तु कुत्रापि नोपदिश्यते एवं वक्तुं शक्यते वा? त्वयापि वक्तुं न शक्यते। आम्नाय वेदवाक्येन सर्वत्र क्रियैव उपदिश्यते इति वक्तुं न शक्यते। क्रियोद्देशेन दधि उपदिष्टं किल। पश्यामः, अग्रे गच्छति।
तदग्रे वक्तव्यं परन्तु भूतोपदेशस्तु जातो वा न वा भूतोपदेशः जातः भूतोपदेशः क्रियते वा न वा मम तावदेव अपेक्षते तदस्ति तर्हि भूतं वस्तु कुत्रापि कर्मकाण्डे नोपदिश्यते एवं वक्तुं न शक्यते भूतोपदेशः अनर्थक्यप्रसङ्गः तदा उच्यते प्रवृत्तिनिवृत्तिविधितच्छेषव्यतिरेकेण भूतं चेत् वस्तु उपदिशति भव्यार्थत्वेन पश्यन्तु तर्हि भवता किं वक्तव्यं सत्यं भोः भूतं वस्तु उपदिशति परन्तु किमर्थं क्रियार्थं भूतं भव्याय उपदिश्यते सिद्धं वस्तु उपदिश्यते साध्यस्य कस्यचित् कृते साध्या का क्रियैव एवञ्च साध्या काचन क्रिया वर्तते तस्याः क्रियायाः कृते भूतं वस्तु उपदिश्यते इति वक्तव्यं अस्तु इदानीं भाष्यकाराः किं वदन्ति क्रियार्थम् उपदिशति इति अहम् अङ्गीकरोमि जानामि क्रियार्थम् उपदिशतु तथापि उपदिष्टं तु भूतं खलु वस्तु उपदिष्टं वस्तु क्रिया भवति वा क्रियार्थम् उपदिशति इति कृत्वा उपदिष्टं वस्तु क्रिया भवति वा न भवति किल तर्हि इदं भवता प्रथमतः अङ्गीकर्तव्यं भूतं वस्तु उपदेष्टुं शक्यते तत्तु अङ्गीकर्तव्यं तर्हि भूतं वस्तु उपदेष्टुमेव न शक्यते इति तु प्रतिज्ञा केनापि न कर्तुं शक्यते तदुच्यते प्रवृत्तिनिवृत्तिविधितच्छेषव्यतिरेकेण भूतं चेदुपदिशति चेद्वस्तु उपदिशति इदानीं दधि उपदिष्टं दधि प्रवृत्तिर्वा निवृत्तिर्वा तदपि नास्ति तच्छेषोपि न प्रवृत्तेः शेषः इति न विधिवाक्यस्य शेषः इति न दध्नः विधिरेव सः दध्ना जुहोति इति अर्थवादो वा नास्ति क्रियाविधिर्वा नास्ति निवर्तकं वचनं वा नास्ति किं तर्हि दधिविधि इति वक्तव्यं दधिभूतं वस्तु तावदेव मम अपेक्षते प्रवृत्तिनिवृत्तिविधि तच्छेषव्यतिरेकेण भूतं दधि चेद्वस्तु उपदिशति किमर्थं भव्यार्थत्वेन अस्तु तदहं स्वीकरोमि भव्यार्थत्वेन उपदिशति चेत् कूटस्थनित्यं भूतं नोपदिशति इति को हेतुः कूटस्थनित्यं आत्मतत्त्वम् अत्र वेदान्तभागे उपदिशति इति अहमपि वदामि तद् नोपदेष्टुं शक्यते इति कुतः तदपि उपदिश्यते उपदेष्टुं शक्यते किल न हि भूतम् उपदिश्यमानं क्रिया भवति दधि क्रियार्थम् उपदिशति परन्तु उपदिश्यमानं तु क्रिया नास्ति क्रियार्थम् उपदिश्यमानमपि क्रिया न भवति न हि भूतम् उपदिश्यमानं क्रिया भवति तदुपरि पृच्छति पूर्वपक्षी पृच्छति सत्यं भोः तथापि अक्रियार्थत्वेपि भूतस्य क्रियासाधनत्वात् क्रियार्थ एव भूतोपदेशः भूतं वस्तु उपदिश्यमानं क्रिया भवति इति नोच्यते मया परन्तु क्रियार्थं तु भवति किल भवतां वेदान्तवाक्येषु कूटस्थम् आत्मस्वरूपम् उपदिश्यमानं क्रियार्थं न भवति इति महद्वैलक्षण्यम् आवयोर्वर्तते इति अस्तु इदं वैलक्षण्यं तिष्ठतु नैष दोषः अनेन दोषः कोऽपि नास्ति कुतः क्रियार्थत्वेपि क्रियानिर्वर्तनशक्तिमत् वस्तु उपदिष्टमेव पुनः तदेव आनयति क्रियार्थम् उपदिशति इति अङ्गीकरोमि परन्तु क्रियानिर्वर्तनशक्तिमत् वस्तु क्रिया वा तदुपदिष्टं किल तर्हि क्रियार्थत्वं किमर्थं कल्प्यते क्रियार्थत्वं तु प्रयोजनं तस्य उपदिष्टस्य वस्तुनः उपदेशः किमर्थम् इत्युक्ते क्रियार्थम् इति क्रिया तु प्रयोजनं तस्य एवं किल उपदिश्यमानं वस्तु क्रिया वा न तर्हि उपदेश अनन्तरं चिन्त्यते इदं किमर्थम् उपदिष्टमिति प्रयोजनाकाङ्क्षायां प्रयोजनं किञ्चित् अवश्यं वक्तव्यं तदा क्रियैव प्रयोजनम् इति एवं प्रयोजनजिज्ञासा कदा भवति इत्युक्ते क्रियार्थत्वं कदा वक्तव्यम् इत्युक्ते उपदेशं श्रुत्वा वस्तुस्वरूपे अवगते यदि इदं किमर्थम् उपदिष्टम् इति जिज्ञासा तिष्ठति चेत् तत्र इदम् एतदर्थम् इति वक्तव्यं यत्र तु वस्तु उपदेशानन्तरम् अवगमे जाते इदं किमर्थम् उपदिष्टम् इति जिज्ञासा एव न जायते कृतकृत्यता एव जायते तत्र क्रियार्थत्वं किमर्थं कल्पनीयम् एतदर्थम् आगच्छति पश्यतु क्रियार्थत्वं तु प्रयोजनं तस्य न च एतावता वस्तु अनुपदिष्टं भवति वस्तु तु उपदिष्टमेव यदि नाम उपदिष्टं किं तव तेन स्यात् अस्तु उपदिष्टम् अङ्गीकरोमि
मया प्रागेव उक्तम् अत्र क्रमेण आगच्छति भाष्यकारः मीमांसकः पृच्छति अस्तु भोः उपदिश्यमानं तु क्रिया न भवति क्रियार्थमेव उपदिश्यति तेन किं त्वं वक्तुम् आगच्छसि इति पृच्छति उच्यते दध्ना होमं भावयेत् अस्तु भो न वस्तुस्वरूपे उपदिष्टे दधि तु वस्तुस्वरूपं वस्तुगत्या वस्तुस्वरूपोपदेशो नाम यूपादिस्वरूपोपदेशः इति स्वीकर्तव्यं यूपाहवनीयादि न्यायेन इत्युक्तं किल यूपाहवनीयन्यायवत् अत्र भवति इत्युक्तं तस्य समाधानम् उच्यमानमस्ति दधिस्वरूपं लोके ज्ञायते तन्न उपदेष्टव्यं लोके अज्ञायमानं किञ्चित् वेदेन उपदिश्यते तदत्र उदाहरणत्वेन स्वीकर्तव्यं यूपाहवनीयादिकम् इदं लोके सिद्धं नास्ति वेदेनैव उपदेष्टव्यं तत्र आहवनीयादिप्रतिपादकवाक्येन आहवनीयम् उपदिश्यते वस्तुगत्या आहवनीयस्य स्वरूपं किम् इति एवमेव उपदेशाय एकं वाक्यं नास्ति किन्तु आहवनीयाग्निसिद्ध्यर्थं ये संस्काराः विधीयन्ते तत् विधायकवाक्यानि सर्वाणि पठित्वा अस्माकं कश्चन बोधो भवति एतद्वाक्यविहितसंस्कारैः संस्कृतम् अग्निस्वरूपम् आहवनीयं नाम एवं बोधो जायते इति वक्तव्यम् एवमेव यूपनिर्माणाय किञ्चित् काष्ठम् उद्दिश्य अनेके संस्काराः विधीयमानाः भवन्ति यूपमष्टाश्रीकरोति यूपं तक्षति यूपम् अनक्ति एवं विधैर्वाक्यैः दृष्टाः अदृष्टाश्च अनेके संस्काराः विधीयन्ते तर्हि तादृशसंस्कारविशिष्टं काष्ठविशेषः यूपः इति यूपो नाम इति यूपस्वरूपम् अवगम्यते लोकात् नावगम्यते अस्तु अवगतम् इतः परं कृतकृत्यता जाता वा कृतकृत्यता न जायते इति कृत्वा तत् किमर्थम् उपदिष्टम् इति जिज्ञासायां सत्यां प्रयोजनाकाङ्क्षायां सत्यां क्रियान्वयेन प्रयोजनं सम्पादयामः यत्र प्रयोजनाकाङ्क्षा न भवति तत्र किमर्थं दुराग्रहः इत्येव उच्यते अनवगता आत्मवस्तूपदेशश्च तथैव भवितुमर्हति तदवगत्या मिथ्याज्ञानस्य संसारहेतोर्निवृत्तिः प्रयोजनं क्रियते इत्यविशिष्टम् अर्थवत्वं क्रियासाधनवस्तूपदेशेन क्रियासाधनीभूतं वस्तु तत्र उपदिष्टं तस्य क्रियैव प्रयोजनम् अत्र तु संसारनिवृत्तिप्रयोजनं तु अस्ति वस्तुस्वरूपज्ञानस्य अस्तु वस्तुस्वरूपे ज्ञाते इतः परं संसारनिवृत्त्यर्थम् अन्या काचन क्रिया कर्तव्या अस्ति वा इत्युक्ते न कर्तव्या इत्यपि वेदान्तवाक्येनैव उपदिश्यते पूर्वमेव इदं सर्वम् उक्तं तदुच्यते तदवगत्य मिथ्याज्ञानस्य संसारहेतोर्निवृत्तिः प्रयोजनं क्रियते नाम विद्यायाः साक्षात् प्रयोजनम् मिथ्याज्ञाननिवृत्तिः मिथ्याभूतस्य अज्ञानस्य निवृत्तिः मिथ्याज्ञानं नाम मिथ्याभूतम् अज्ञानं तत् संसारहेतुः मिथ्याभूतं ज्ञानम् इति न मिथ्याभूतम् अज्ञानं तस्य निवृत्तिः तत् संसारहेतुः तर्हि संसारनिवृत्तिरपि भवति इत्येवं मुमुक्षोः परमपुरुषार्थः स एव इति तत् प्रयोजनं क्रियते उत्पाद्यते इति कृत्वा इति अविशिष्टम् अर्थवत्वं तु तुल्यम् एवञ्च अत्र केवलवस्तूपदेशेनापि क्रियान्वयं विनापि प्रयोजनं लब्धं प्रयोजने लब्धेपि पुनः बलात् क्रियान्वयः कर्तव्यः इत्यस्ति वा नास्ति तावदेव इति कृत्वा मया उक्तं किल इदानीमेव मिथ्या च तदज्ञानं च मिथ्याज्ञानं यतः संसारकारणत्वम् इत्युक्तम् अतः संसारहेतोः इत्यस्ति किल संसारहेतुत्वं यदा वक्तव्यं तदा अज्ञानमेव तत्र ग्राह्यं मिथ्याभूतं ज्ञानम् इति स्वीकारे अध्यासः इति भविष्यति अध्यासस्य संसाररूपत्वमेव अस्ति संसारहेतुत्वम् इति नापेक्षते शक्यते वक्तुं न शक्यते इति न क्रमेण एकः अध्यासः अन्यस्य अध्यासस्य हेतुः इति भवति कर्तृत्वाध्यासः अन्यस्य अध्यासस्य हेतुः परन्तु किमर्थं मूलाज्ञानमेव स्वीकुर्मः इति तावदेव
समापयामः अनन्तरं श्वः